वासुदेवाय। अथ षष्ठोऽध्यायः। मैत्रेय उवाच। देवगणाः सर्वे रुद्रानीकैः पराजिताः। शूलेपट्टिशनिस्त्रिंश गदा परिघमुत्करैः। सञ्छिन्न भिन्न सर्वाङ्गाः सर्त्विक्सभ्या भयाकुलाः। स्वयंभुवे नमस्कृत्य कासन्येनैतन्यवेदयन्। उपलभ्ये पुरैवेतत् भगवानब्जे सम्भवः। नारायणश्च विश्वात्मा न कस्याद्वर्मीयतुः। तदा कर्णविभुः प्राह तेजीयसि कृतागसि। क्षेमाय तत्र सा भूयान् न प्रायेण बुभूषताम्। अथापि यूयं प्रतिकिल्बिषाभवम् ये वर्हि सौभाग्यभाजं परादुः। प्रसादयत्वं परिशुद्धचेतसा क्षिप्रप्रसादं प्रगृहीताङ्घ्रिपद्मम्। आशासानाजीवितमध्वरस्य लोकः सपालः कुपितेन यस्मिन्। तमासु देवं प्रियाविहीनं क्षमापयध्वं हृदि विद्धं दुरक्तैः। नाहं न यज्ञो न च यूयमन्ये ये देहि भाजो मुनयश्च तत्त्वं। विदुः प्रमाणं बलवीर्योर्वा यास्यात्मतन्त्रस्य कौपायं विदित्सेत्। सा इत्थमादिस्य सुरानजस्तैः समन्वितः पितृभिः सप्रजेशैः। ययौ सुधृष्ट्यान्निलयं पुरद्विषः कैलासमत्रिप्रवरं प्रियं प्रभोः। जन्मौषधि तपो मंत्र योग सिद्धैर्नरेतरैः। जुष्टं किन्नरगन्धर्वै रप्सरोभिर्व्रतं सदा। नानामणिमयैः शृङ्गैः नानाधातु विचित्रितैः। नानाद्रुमलतागुल्मैः नानामृगगणाव्रतैः। नानामलप्रस्रवणैः नानाकन्दरसानुभिः। रमणं विहरन्तीनां रमणैः सिद्धयोषितां। मयूरकीकाभिरुतं मदान्धालिविमूर्छितं। प्लावितैरक्तिकण्ठानां कूजितैश्च पतत्रिणाम्। आह्वयन्तुं विबुद्धस्तैः द्विजान् कामदुघैर्द्रुमैः। व्रजन्तमिव मातङ्गैः गृणन्तमिव निर्झरैः। मन्दारैः पारिजातैश्च सरलैश्चोपशोभितं। तमालैः शालतालैश्च कोविदारासनार्जुनैः। चूतैः कदम्बैर्नीपैश्च नागपुन्नागचम्पिकैः। पाटिलाशोकबकुलैः कुन्दैः कुर्बकैरपि। स्वर्णाढशतपत्रैश्च वररेणुकजातिभिः। कुब्जिकैर्मल्लिकाभिश्च माधवीभिश्च मण्डितम्। पनसोदुम्बिरास्वत्थ रक्षन्यग्रोधहिङ्गुभिः। भूर्जैरोषधिभिः पूगैः राजपूगैश्च जम्बुभिः। खर्जूराम्रातकाम्राद्यैः प्रियालमधुकेङ्गुदैः। द्रुमजातिविरण्यैश्च राजितं वेणुकीचकैः। कुमुदोत्पलकहिलार शतपत्रवनर्धिभिः। नलिनीषु कलं कूजत् खगवृन्दोपशोभितम्। मृगैः शाखमृगैः क्रोडैर्मृगेन्द्रैरिक्षशल्यकैः। कवयैः शरभैर्व्याघ्रैः रुर्भिर्महिषादिभिः। कर्णान्तरैकपदाश्वास्यैः निर्जुष्टं रकिनाभिभिः। कदलीखण्डसंरुद्ध नलिनी पुलिनश्रियं। पर्यस्तं नन्दया सत्याः स्नानपुण्यतरोदया। विलोक्य भूतेश गिरिं विविधा विस्मयं ययुः। तदृशुस्तत्र ते रम्याम् अलकां नाम वै पुरीं। वनं सौगन्धिकं चापि यत्र तन्नाम पङ्कजं। नन्दाचालकनन्दा च सरितौ बाह्यतः पुरः। तीर्थपादपदाम्भोज रजसातीव पावने। ययोः सुरस्त्रियः छत्रवरुह्य सुधिष्यतः। क्रीडन्ति पुंसः सिञ्चन्त्यो विगाह्य रतिकर्ष।
दर्शिताः ययोस्ततः स्नानविभ्रष्ट नवकुङ्कुम पिञ्जरम् वितृशोऽपि पिबन्त्यम्भा पायेयन्तो गजागजीः तारहेम महारत्न विमान शतसङ्कुलाम् तुष्टां पुण्यजनस्त्रीभिः यथा खंसतडिद्घनम् हित्वा यच्चेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैः कामदुघैर्हृदयम् चित्रमाल्यफलच्छदैः रक्तकण्ठिखगानीक स्वरमण्डित षट्पदम् कलहंस कुलपृष्ठं खलदण्ड जलाशयं वनिकुञ्जर संघ्रष्ट हरिचन्दन वायुना अधिपुण्ये जनस्त्रीणां मुहुरुन्मथ यन्मनः वैदूर्याकृत सोपाना वापे उत्पलमालिनीः प्राप्ताः किं पुरुषै दृष्ट्वा ता आराधत सुरभटं स योजन शतोत्सेधः पादोन विटपायतः पर्यक्रता जलच्छायो निर्नीडस्तापवर्जितः तस्मिन् महायोगमये मुमुक्षु शरणे सुराः ददृशुः शिव मासीनं त्यक्तामर्षमिवान्तकम् सनन्दनाद्य महासिद्धैः शान्तैः संशान्तिविग्रहम् उपास्यमानं सख्या च भद्रा गुह्यति रक्षसाम् विद्या तपो योगपथ मास्थितं तमिधीश्वरम् चरन्तं विश्वसुहृदं वात्सल्यालोकमङ्गलम् लिङ्गं च तापसाभीष्टं भस्मदण्डजटाजिनम् अङ्गीन सन्ध्याभृरुचा चन्द्रलेखां च बिभृतम् उपविष्टं दर्भमय्यां रस्यां ब्रह्म सनातनं नारदाय प्रवोचन्तं पृच्छते शृण्वतां सतां कृत्वोरौ दक्षिणे सभ्यं पादपद्मं च जानुनि बाहुं प्रकोष्ठे क्षमालामासीनं तर्कमुद्रयाम् तं ब्रह्म निर्वाण समाधिमाश्रितं व्युपाश्रितं गिरिशं योगकक्षां सलोकपाला मुनयो मनोना माद्यं मनुं प्राञ्जलयः प्रणेमुः सतोऽपि लभ्यागतमात्मयोनिं सुरासुरेशैरविबन्दिताङ्घ्रिः उत्थाय चक्रे शिरसाभिबन्धन् मर्हत्तमः कस्य यथैव विष्णुः तथा परे सिद्धगणा महर्षिभिर्ये वै समन्तादनुनीललोहितं नमस्कृतः प्राह शशाङ्कशेखरं कृतप्रणामं प्रहसन्निवात्मभूः ब्रह्मोवाच जाने त्वामीशं विश्वस्य जगतो योनि विजयोः शक्तेः शिवस्य च परं यत्तद् ब्रह्म निरन्तरं त्वमेव भगवन्नेतत् शिवशक्त्योः स्वरूपयोः विश्वं सृजसि पास्यसि क्रीडन्नोडिपटो यथा त्वमेव धर्मार्थदुघाभिपत्तये दक्षिणसूत्रेण ससर्जिताध्वरम् त्वयैव लोके वसिताश्च सेतवो यान् ब्राह्मणाः श्रद्दधते धृतव्रताः त्वं कर्मिणां मङ्गलमङ्गलानां कर्तुस्म लोकं तनुषे स्वः परं वा अमङ्गलानां च तमस्त्रिमुल्बणं विपर्ययः केन तदेव कस्यचित् न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्यपृथग्दिद्रक्षतां प्रायेण रोषोऽभिभवेद्यथा पशुं पृथग् धिया कर्मद्रशो दुराशयाः परोदयेनार्पितहृद्रजोनिशं परान्दुरुक्तैर्वितुदन्त्यरुन्तुदास्तान् मा बधिदैव वधान् भवद्विधः यस्मिन् यदा पुष्करनाभमायया दुरन्तया स्पृष्टधियः पृथग्द्रशः कुर्वन्ति तत्र ह्यनुकम्पया कृपां न साधवो दैव बलात् प्रतिक्रमम् भवांस्तु पुंसः परमस्य मायया दुरन्तया स्पृष्टमतिः समस्तदृक्तया हतात्मा स्वनुकर्म चेतः स्वनुग्रहं कर्तुमिहार्हसि प्रभो कुर्वध्वरस्योद्धरणं हतस्य भोस्त्वया समाप्तस्य मनो प्रजापतेः नायत्रिभागं तव भागिनो ददुः को यज्जनो येन मखो निनीयते जीवताद्यजमानोऽयं प्रपद्येताक्षरी भगः भृगोः स्म श्रोणीरोहन्तो पूष्णो दन्ताश्च पूर्ववत् देवानां भग्नगात्राणां
ऋत्विजां चायुधास्मभिः भवतानुगृहीतानाम् आशो मन्योस्त्वनातुरम् एष ते रुद्रभागोऽस्तु यदुच्छिष्टोध्वरस्य वै यज्ञस्ते रुद्रभागेन कल्पितामद्य यज्ञहन्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रसान्त्वनं नाम षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।